यन्नमन्तां प्रतिशस्त्रस्वयाध्यक्षेण पृतनाजयेम मम देवा विहवे सन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः ममान्तरिक्षमृगोपमस्तु मह्यं वादः पवतां कामे अस्मिन् मयि देवा द्रविणमायजन्तां मय्याशीरस्तु मयि देवहूतिः होतारावनिषन्त पूर्वे रिष्टास्याम तनुवासु वीराः मह्यं यजन्तु मम यानि हव्याकूतिः सत्यामनसो मे अस्तु येनो मानिगाङ्गतमर्चनां विश्वे देवासो अधिवोचतमे देवी षडुर्वीरुरुणः कृणोत विश्वे देवास इह वीरयध्वम् स्महि प्रजया मातनोभिर्मारथामद्विषते सोमराजन् मन्युं प्रतिनुदन् पुरस्ताददर्थो गोपाः परिपाहि नस्त्वम् यन्तु निगुतः पुनस्ते महिषाञ्चित्तं प्रबुधा विनेशतु धाता धातॄणां भुवनस्य यस्पतिर्देवगुंसवितारमभिमातिशाहम् इमं यज्ञमश्विनो बृहस्पतिर्देवाः पान्तु यजमानन्यर्थात् नो महिषः शर्म यगुंसदस्मिन् हवे पुरुहूतः पुरुक्षु प्रजायै हर्यश्वमृडयेन्द्रमानो रीरिषो मापरादाः येन सपत्ना अपते भवन्त्विन्द्राग्निभ्यामवबाधामहे रुद्रादित्या उपरिस्पृशं मोग्रञ्जेत्तारमधिराजमकृरन् सर्वाञ्चमिन्द्रममुतो हवामहे योगो जिद्धनजित् अश्वजिद्यः नो यज्ञं विहवे जुषस्वास्य कुर्मो हरिवो मेदिनन्द्वात्मन्वद सृजता कामयता समात्मना पद्येयेति आत्मन्नात्मन्नित्यामन्त्रयता तस्मै दशमगुंहूतः प्रत्यशृणोत् दशहूतो भवतु दशहूतो हवैनामैषः वा एतं दशहोतगोसन्तौ दशहोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता सप्तमगुंहूतः प्रत्यशृणोत् सप्तहूतो भवतु सप्तहूतो हवैनामैषः वा एतगुं सप्तहूतगुं सन्तम् सप्तहोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता तस्मै षष्ठगुंहूतः प्रत्यशृणोत् षड्भूतो भवतु षड्भूतो हवैनामैषः एतगो षड्भूतगोसन्तौ षड्भूतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता तस्मै पञ्चमगुंहूतः प्रत्यशृणोत् पञ्चभूतो भवतु पञ्चभूतो हवैनामैषः वा एतं पञ्चभूतगुं सन्तम् पञ्चहोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता तस्मै चतुर्थगुंहूतः प्रत्यशृणोत् चतुर्हूतो भवतु चतुर्हूतो हवैनामैषः वा एतगो चतुर्हूतगोसन्तौ चतुर्होतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः समब्रवीत् तम्मै मेनेदिष्टगुंहूतः